प्रसीद प्रसीद प्रियं वेङ्कटेशं प्रयच्छ प्रयच्छ श्रीनिवास गोविन्द श्री वेङ्कटेश गोविन्द भक्तवत्सल गोविन्द भागवत प्रिय गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द गोविन्द हरि श्रियाध्यासितवक्षसं सितचेतनमन्दारं श्रीनिवासमहं भजे अथ संकल्पः श्रीमदादिवराह क्षेत्रे विराजमानस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री पद्मावती जाने भगवतः श्री वेङ्कटेश्वर स्वामी दिव्य चरण सन्निधौ भगवतः मम उपात्ता समस्त हृदक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे शोभन मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योः मध्यदेशे समस्त ब्राह्मण गुरुचरण हरिहर सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन षष्टि संवत्सराणां मध्ये स्वस्ति श्री क्रोधिनाम संवत्सरे पुष्यमासे शुक्लपक्षे वैकुण्ठ एकादशि पर्वदिने शुभतिथे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टाय शुभनिधौ ఎవరి గోత్రం పేర్లు వాళ్ళు చెప్పుకోండి. अस्माकं सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य पुरुषार्थ अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध पुरुषार्थ इष्टकाम्य सिद्ध्यर्थं मनोभीष्टफल सिद्ध्यर्थं श्री अलिवेलुमंगा समेत श्री वेंकटेश्वर स्वामी परिपूर्ण अनुग्रहेण प्रसाद सिद्ध्यर्थं सकल सुख
సమస్తానాం అసాధ్య వ్యాధీనాం నివారణార్థం సర్వయజ్ఞ ఫలప్రాప్త్యర్థం సమస్త పాపక్షయార్థం శ్రీ మహావిష్ణు అనుగ్రహ ప్రాప్త్యర్థం లోక కళ్యాణార్థం మమ కుటుంబ క్షేమార్థం శ్రీ మహావిష్ణు అనుగ్రహేణ శ్రీ వెంకటేశ్వర సహస్రనామ స్తోత్రకోటి జపయజ్ఞం పారాయణం అన్యోన్య భక్త బృంద సహాయేన కారయిష్యే स्वकीयावभिददरो दक्षिणो यजपाणिः तावन्मात्रं भवाब्धिं तमेति भजता मूर्वो वामपाणिः श्रीवत्साङ्कश्च लक्ष्मीर्यजरचलसता तं भजे वेङ्कटेशं श्रीपद्मावती अलवेर्मङ्गमसमेत श्री वेङ्कटेशं चेताभ्योर्महवं ध्यायामि ध्यानं समर्पयामि आवाहयामि देवसचिदगन्धव्रतेता यद्रहासमिदं पुण्यं सर्वपापहरो हरः श्रीपद्मावती अलवेर्मङ्गमसमेत श्री वेङ्कटेशं चेताभ्योर्महवं आवाहयामि देवदेव जगन्नाथ रत्न क्लेशनाशन रत्न सिंहासन निर्यं गृहाण मधुसूदन श्री पद्मावती अलवेर्मंगम समेत श्री वेंकटेशं देवताभ्यो नमः वं रत्न खचित सिंहासनं समर्पयामि श्री पद्मावती अलवेर्मंगम समेत श्री वेंकटेशं देवताभ्यो नमः वं अंशुक सहित यज्ञ उपवेदन सरायामि यज्ञ सरायामि यज्ञ उपवेदार्थं अस्तां समर्पयामि चंदनागर कस्तूरी धनसार समन गंधम गृहाण गोविंद नाम गंधा चतुरालय श्री पद्मावती अलवेर्मंगम समेत श्री वेंकटेशं देवताभ्यो गृहाण भगवान मातृ संघ संस्थित श्री पद्मावती अलवेर्मंगम समेत श्री वेंकटेशं देवताभ्यो नमः वं पादयोः पाद्यं समर्पयामि कुरुष्वमे दया देव संसारादिभयापः दरिक्षीर फलोपेतं गृहाणां नमस्ते श्री पद्मावती अलवेर्मंगम समेत श्री वेंकटेशं देवताभ्यो नमः वं हस्तयोः अर्घ्यं समर्पयामि सजान प्रवीणश्च गोपी हस्ताम्बुजार्चितः मुनिपत्नाहृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धत्र सन्द्रन्दन समोपः सदुद्यान विलासी च रासक्रीडापरायणः करुणागर्जितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुति सम्प्रीतः कुब्जा यौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चस्य सिद्धार्थसिद्धसङ्कल्पा सिद्धिदसिद्धिसाधनः वृषाणि वृषभो विष्णो वृषभध्वो वृषोदरः वर्धनो वर्धमानश्च विवेकस्तुतिसागरः शूलो दुर्गरूपाग्नि महेन्द्रो वसुदो वसुः लैकरूपो बृहद्रूपः विविधप्रकाशनः ओजस्तेजो रुचिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो औषधं जगत्सेतु सत्यधर्मपराक्रमः निरवज्जो निरञ्जनः निर्वैरो निरहङ्कारो निर्सम्भो निरसूयकः अनन्तोऽनन्तबाहुरु अनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रो अनन्ताङ्गो अनन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ऊर्ध्वमूर्ध्वोर्ध्वशाककः ऊर्ध्वमूर्ध्वाजरक्षी च ऊर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महाननीयमा सुषमा चित्रमालिकः नमस्सु नवसो ज्योतिर्नभस्वानिन्नभा नभः प्रभुर्यो प्रभुशक्तो मयि
जान प्रवीणश्च गोपी हस्ताम्बुजार्चितः मुनिपत्न्यामृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्तत्र सन्त्रन्दनसमोपः सदुद्यानविलासी च रासक्रीडापरायणः करुणागर्जितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुति सम्प्रीतः कुब्जा यौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमापङ्गपञ्चस्यः कंसग्रीवा निरवज्जो निरञ्जनः निर्वैरो निरहङ्कारो निर्जम्भो निरसूयकः अनन्तोऽनन्तबाहूरु अनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रोऽनन्ताङ्गोऽनन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ऊर्ध्वमूर्ध्वोर्ध्वशाखकः ऊर्ध्वमूर्ध्वाधरक्षी च ऊर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महाननीया गरिमा सुषमा चित्रमालिकः नभस्सुर्नभसो ज्योतिर्नभस्वानिर्नभानभः प्रभुर्विभो मयि आनन्दो महासूर्यो द्वादशादित्यचूडालः कल्पधूमाराक्षभिः हिरण्यकोरस्थलभिन्नकः सिंहमुखो नखः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्य सिद्धसाध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गी केटी महेश्वासी कपाली मुसलीहनी वासी शूली महाबाहुर्जरघ्नो रोगरुण्टकः मौञ्जी छात्रकोदण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्टिकः अहीनसेन प्रीतः आदितेयो नगो हरिः नमस्ते सर्वस्तसिंहोभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमा पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः पद्मावती प्रिय प्रसन्नमूर्ति अभयहस्ता अक्षय वरदा शङ्खचक्रधर शार्ङ्गगदाधर विरजातीर्थस विरोधि मन्थन शालग्रामधर सहस्रनाम
वल्लभ लक्ष्मणाग्रज कस्तूरि तिलक काञ्चनाम्बरधर गरुडवाहन गजराज रक्षक गोविन्द गोविन्द हरि गोविन्द गोकुल नन्दन गोविन्द